धारावाहिकं गीताप्रश्नोत्तरं पञ्चमोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। अर्जुन उवाच। हे भगवन्, तव वचनैः अहं नितरां भ्रमितः अस्मि। त्वं कदाचित् कर्मणां त्यागम् अर्थात् साङ्ख्ययोगं प्रशंससि, कदाचित् च कर्मयोगं हि प्रशंससि। किमर्थम् एवम्? अतः अनयोः द्वयोः साधनयोर्मध्ये यत् मत्कृते कल्याणकारकं स्यात् तदेव निश्चितरूपेण वद। किमर्थं वा माम् एवं भ्रामयन् अस्मि प्रभो? श्रीकृष्ण उवाच। अहो, नाहं त्वां भ्रामयन् अस्मि अर्जुन। साङ्ख्ययोगः यथा कल्याणकारी वर्तते तथैव कर्मयोगः अपि कल्याणकारी एव। अर्थात् एतौ उभावपि कल्याणकारकौ स्तः। तथापि वास्तविकदृष्ट्या साङ्ख्ययोगस्य अपेक्षया कर्मयोगः श्रेष्ठः कथ्यते। अतः त्वं कर्मयोगी भव। भगवन्, त्वया कर्मयोगः श्रेष्ठः इत्युक्तम्, परन्तु तत् कथम्? पार्थ, त्वं मम वचनं सधैर्यम् अवगन्तुं प्रयत्नं कुरु। शृणु, यः न कदापि द्वेष्टि न च किमपि कामयते सः कर्मयोगी हि सन्न्यासी आख्यायते। एतादृशः द्वन्द्वरहितः सन्न्यासी संसारबन्धनात् सहजतया सुखपूर्वकं च प्रमुच्यते। तर्हि साङ्ख्ययोगी परिणामे यत् फलं प्राप्नुयात्, कर्मयोगी अपि तदेव फलं प्राप्नुयात् किम्? द्वयोः फलप्राप्तौ कोऽपि भेदः नास्ति वा? तयोः फलयोर्मध्ये न कोऽपि भेदः स्यात् अर्जुन। ये अज्ञानिनः ते हि साङ्ख्ययोगस्य कर्मयोगस्य च फलं पृथक् पृथक् पश्यन्ति, कथयन्ति च। परन्तु ये ज्ञानसम्पन्नाः पण्डिताः ते एवं न पश्यन्ति। यतोहि द्वयोर्मध्ये कमपि योगं समाश्रितः सन् द्वयोः फलं साधकः प्राप्नोति। अर्थात् यत् फलं साङ्ख्ययोगी प्राप्नोति तदेव फलं कर्मयोगी अपि। अतः यः साधकः द्वयोः एकं फलं पश्यति सः हि यथार्थं पश्यति। यदि द्वयोः फलम् एकमेव अर्थात् समम्, तर्हि कर्मयोगः कथं श्रेष्ठः भगवन्? हे पार्थ, कर्मयोगं विना अर्थात् सिद्ध्यसिद्ध्ययोः समतायाः स्वानुभवं विना साङ्ख्ययोगः न सिद्ध्यति। परन्तु कर्मयोगी सिद्ध्यसिद्ध्योः समः भूत्वा तत्क्षणात् हि समं ब्रह्म अधिगच्छति। कर्मयोगद्वारा कथं वा केन प्रकारेण च सः साधकः ब्रह्म प्राप्नुयात्? अत्र मां शङ्का बाधमाना अस्ति। अतः एतस्याः निवारणं कुरु प्रभो। शङ्का किमर्थं तव? शृणु, इन्द्रियाणां यः संयमी शुद्धान्तःकरणं यस्य, यः शरीरं वशीकर्तुं समर्थः, सर्वेषु प्राणिषु यः स्वकीयम् आत्मानं लोकते च, इत्येतादृशः कर्मयोगी कर्माणि कुर्वन्नपि कर्मभिः न लिप्यते। अर्थात् सः परमात्मानं प्राप्नोति। कथं वा ज्ञानयोगी विषयेभ्यः निर्लिप्तः सन् तिष्ठति भगवन्? सदसतोः तत्त्वज्ञानी पुरुषः सर्वदा सत्स्वरूपे स्थितः भवति। सः नेत्राभ्यां पश्यन्, कर्णाभ्यां शृण्वन्, त्वचा स्पृशन्, नासिकया जिघ्रन्, पेयखाद्यादीनि खादन्, चरणाभ्यां गच्छन्, स्वपन्, प्राणान् श्वसन्, वाण्या जल्पन्, मलमूत्रे विसृजन्, कराभ्यां गृह्णन्, पलके उन्मिलन्, निमिलन् च अपि इन्द्रियाणि स्वेषु स्वेषु विषयेषु प्रवर्तमानानि सन्ति इति अन्तःकरणे धारयन् अहं स्वयं तु न किमपि कुर्वन्नस्मि न वा किमपि कारयन्नस्मि एव इति अनुभूय विषयेभ्यः सः सर्वदा निर्लिप्तः भवति।
भगवन् ज्ञानयोगी कर्मयोगी च एतौ द्वावपि यथा कर्मभिः निर्लिप्तौ तिष्ठतः परन्तु एवं निर्लिप्ततया स्थातुम् अन्यः कश्चिदपि उपायः नास्ति वा? कुतः न अर्जुन? अवश्यमस्ति अन्यः उपायः अपि। सः च भक्तियोगः इति ज्ञायताम्। यः भक्तियोगी सः विषयसङ्गं त्यक्त्वा समस्तकर्माणि अन्तःकरणद्वारा परमात्मनि समर्प्य कर्माणि आचरति। अतः सः अपि यथा कमलपत्रे जलं न तिष्ठते तथैव पापकर्मादिभिः न कदापि लिप्यते। भगवन् भक्तियोगी त्वयि एव समर्पण उद्देश्येन कर्म करोति इति तु मया अवगतम् परन्तु कर्मयोगी केन उद्देश्येन कर्म करोति? आम्, कर्मयोगी शरीरस्य इन्द्रियाणां मनसः बुद्धेः च ममत्वं फलासक्तिं च परित्यज्य अन्तःकरणस्य शुद्ध्यर्थम् एव कर्म करोति। एतादृशः कर्मयोगी फलेच्छां विसृज्य नैष्ठिकीं शान्तिं लभते। परन्तु यः कर्मयोगस्य योग्यः न सः कामनादिभिः कर्मफलासक्तः सन् निबध्यते। एवमेव ज्ञानयोगी चेत् केन प्रकारेण कर्म करोति भगवन्? ज्ञानयोगी शरीरम् इन्द्रियाणि मनः च वशीकृत्य मनसा सर्वाणि कर्माणि नवद्वाररूपे शरीरे सन्न्यस्य न वा कुर्वन् न च कारयन् स्वस्वरूपे अर्थात् आत्मस्वरूपे आनन्दपूर्वकं तिष्ठति। भगवन् ज्ञानयोगी न वा कर्म करोति न च कारयति इत्युक्तं त्वया परन्तु किं परमात्मा एव कर्मार्थं बाध्यपूर्वकं तं कर्मणि नियोजयति किम्? न हि अर्जुन, परमात्मा न कस्यचिदपि कर्तृत्वं रचयति न वा केनचित् कर्म कारयति न हि वा कर्मणा सह फलस्य संयोगं हि करोति। परन्तु मनुष्याः स्वकीयेन स्वभावेन एव कर्म कुर्वन्ति, स्वात्मनि कर्तृत्वम् आरोपयन्ति। तस्मात् हि कर्मफलेन सह स्वतः सम्बन्धः भवति। तर्हि परमात्मा कस्यचिदपि कर्तृत्वादीनि न रचयति किन्तु प्राणिनां कर्मफलं तु ग्रहीष्यति किल? कस्यचित् कर्मफलम् अर्थात् पापपुण्यादिकं सर्वव्यापि परमात्मा नैव कदापि ग्रहीष्यति अर्जुन। परन्तु अज्ञानेन आवृताः मूढमतयः मनुष्याः मुह्यन्ति, अर्थात् स्वयमेव कर्मणां कर्तृत्वं भोक्तृत्वं च मन्यन्ते। तस्मादेव ते वारं वारं जायन्ते म्रियन्ते च। ज्ञानाभावात् तेषां गमनागमनरूपा संसृतिः एवमेव सततं प्रवर्तते। तर्हि किं भगवन् सर्वे अपि प्राणिनः स्वात्मानं कर्तारं भोक्तारं च मत्वा मोहिताः भवेयुः वा? सर्वे न हि अर्जुन। ये आत्मज्ञानद्वारा स्वस्मिन् स्थितम् अज्ञानं नाशितवन्तः तेषां तत् सूर्यप्रकाशवत् ज्ञानं तान् कर्तृत्व भोक्तृत्वरहितान् विधाय परमात्मानं प्रकाशयति, अर्थात् तान् परमात्मानम् अनुभावयति। भगवन् तत् परमात्मतत्त्वं पुनः अन्ये अपि अनुभवेयुः किम्? येषां मनुष्याणां बुद्धिः मनः च परमात्मनि एव तदाकारे तिष्ठतः तर्हि ते परमात्मनि एव स्थिताः सन्ति इति अवगच्छ अर्जुन। एतादृशाः परमात्मपरायणाः साधकाः ज्ञानेन पापपुण्यरहिताः सन्तः परमात्मानं प्राप्नुवन्ति, ततः तेषां पुनर्जन्म न भवति। परमात्मानम् अनुभवतां तेषां महापुरुषाणां ज्ञानं व्यवहारकाले कीदृशं भवति भगवन्? अर्जुन, तादृशाः तत्त्वज्ञानसम्पन्नाः महापुरुषाः
विद्या विनयादिसद्गुणैः सम्पन्नः ब्राह्मणः, चाण्डालः, गौः, शुनकः, हस्ती इत्यादिषु समस्तप्राणिषु समरूपं परमात्मानं पश्यन्ति। अर्जुन, त्वमपि एतादृशः समदर्शी भव इति। भगवन्, यदि केनापि समदर्शिना स्तीयते तर्हि तस्मिन् किं वैलक्षणं स्यात्? यस्य मनः साम्यावस्थायां स्थितं भवति सः इहैव अर्थात् जीवितावस्थायाम् एव संसारं जितवान्, इत्युक्ते संसारात् उत्तीर्णतां गतवान्। यतोहि ब्रह्म सदैव निर्दोषयुतं समं च अस्ति। अतः सः परमात्मनि एव स्थितः भवति। भगवन्, अस्मिन् समरूपे परमात्मनि स्थातुं कः उपायः? अर्जुन, यः साधकः प्रियम् अप्रियम् अनुकूलं प्रतिकूलम् इत्यादेः यस्याः कस्याः अपि परिस्थितेः प्राप्तौ सत्यां न कदापि हृष्यति न वा उद्विग्नः हि भवति। एतादृशः मोहरहितः स्थिरबुद्धिः ब्रह्मज्ञः साधकः सदा परमात्मनि एव स्थितः भवति। सा स्थितिः कथं प्राप्यते भगवन्? यः कल्याणकामी पुरुषः बाह्यपदार्थेषु सङ्गरहितः भवति सः आत्मनि एव सात्विकं दिव्यं वा सुखम् अनुभवति। तस्मादेव सः परमात्मना सह एकीभूय अक्षयं सुखम् अनुभवति। बाह्यपदार्थेषु या सहजासक्तिः ततः कथं विमोक्तुं शक्यते भगवन्? हे अर्जुन, तदर्थं सम्यक् विचारणायाः आवश्यकता अस्ति। विषयेन्द्रियसंयोगजन्याः यावन्तः बाह्यिकभोगाः सन्ति ते सर्वे दुःखयोनिरूपाः कथ्यन्ते। एते हि मनुष्यजीवने दुःखोत्पादकाः आद्यन्तवन्तः आगमापायिनः च सन्ति। परन्तु यः विवेकी पुरुषः सः तेषु न कदापि रमते। भगवन्, ये भोगविषयेषु विरक्ताः स्युः तेषां किमपि वैशिष्ट्यं स्यात् किम्? आम्, महद्वैशिष्ट्यम् अस्ति अर्जुन। यः मनुष्यः स्वदेहस्य विमोक्षणात् प्राक् कामक्रोधादिभ्यः समुद्भवं वेगं सोढुं शक्नोति, अर्थात् यदि तत्समये तस्मिन् मनुष्ये कामक्रोधजन्यवेगः हि उत्पन्नः नैव भवति, तर्हि सः सुखी योगी शूरवीरः सुजनः वा आख्यायते। तेन वैशिष्ट्येन साधकस्य किं भवेत् भगवन्? कामक्रोधादिभिः रहितः साधकः परमात्मसम्बद्धं दिव्यसुखम् अनुभवति। सः निर्मलचित्तपुरुषः सर्वदा परमात्मनि एव रमते। तस्य ज्ञानं नित्यं प्रकाशते। सः ब्रह्मस्वरूपः साधकः शान्तं ब्रह्म अधिगच्छति इति तस्य वैशिष्ट्यम् अवगच्छ अर्जुन। अन्ये साधकाः अपि कदाचित् तत् शान्तं निर्वाणब्रह्म प्राप्नुयुः वा भगवन्? आम्, अन्ये अपि तद् ब्रह्म प्राप्तुम् अर्हन्ति अवश्यमपि। येषां शरीरम् इन्द्रियाणि मनः च वशीभूतानि सन्ति, येषां मनोगताः सर्वसंशयाः नष्टाः, येषाञ्च समस्तपापानि भस्मीभूतानि सन्ति, ते विवेकवन्तः साधकाः निर्वाणब्रह्म प्राप्तुमर्हाः। एतत् निर्वाणं ब्रह्म प्राप्तवतां पुरुषाणां लक्षणानि कानि स्युः भगवन्? ते निर्वाणं ब्रह्म प्राप्तवन्तः साधकाः कामक्रोधादिभिः रहिताः भवन्ति। तेषां मनोबुद्ध्यादिकं स्ववशे भवति। ते आत्मस्वरूपस्य साक्षात्कारिणः भवन्ति। एतादृशाः ज्ञानयोगिनः इह लोके परलोके सर्वत्र च निर्वाणं ब्रह्म अधिगच्छन्ति।
एतत् निर्वाणं ब्रह्म अन्यविधेन साधनेन अपि प्राप्तुं शक्यं किं केशव? आम्, शक्यम् अवश्यम्। ध्यानयोगेन तत् प्राप्तुं शक्यते। यः ध्यानसाधकः बाह्यविषयान् बहिः कृत्वा, इत्युक्ते सर्वविषयान् परित्यज्य स्वकीयां दृष्टिं भ्रुवोर्मध्ये संस्थाप्य च बाह्याभ्यन्तरे सञ्चारिणौ प्राणापानौ अथवा पूरकरेचकौ समौ करोति, सः इन्द्रियं, मनः, बुद्धिः, इच्छा, भयं, क्रोधः इत्यादिभिः रहितः मोक्षपरायणपुरुषः सदा मुक्तः एव स्यात् इति सम्यक् ज्ञायताम् अर्जुन। भगवन्, इतोपि सुगमम् अन्यदपि साधनम् अस्ति किम्? येन मनुष्यः सुखपूर्वकं मुक्तः भवेत्। इतोपि सुगमः तु भक्तियोगः वर्तते। यः मनुष्यः मां सर्वलोकानां महेश्वरं, समस्तप्राणिनां परमं मित्रं, सम्पूर्णयज्ञानां तपसाञ्च भोक्तारं जानाति, दृढतापूर्वकं मन्यते च, आत्मानं न भोक्तारम् अपि तु केवलं भगवतः दासं मन्यते, सः ब्रह्मरूपां परां शान्तिं लभते। इति श्रीमद्भगवद्गीता मूलग्रन्थम् अनुसृत्य सज्जीकृते सरलप्रश्नोत्तरेऽस्मिन् कर्मसन्न्यासयोगः नाम 5मोऽध्यायः सम्पूर्णः। श्रीकृष्णार्पणमस्तु।